वन्दे संस्कृतमातरं सर्वेभ्यः सुप्रभातं। स्वस्ति श्री शार्वरि आश्वयुज शुक्लपञ्चम्याः बुधवासरस्य तदनुविंशत्युत्तरद्विसहस्रवर्षस्य अक्टोबर् 21 दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृतभारती तेलङ्गाणा। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचिका श्रीपूर्णा नूकल। वार्ता संपादकः श्री अडुसुवल्ली प्रभाकर शर्मणः। अद्यतनवार्ताः। जम्मू काश्मीरे सोफियान् जनपदे सीमसुरक्षासैनिकानाम् आतङ्कवादिनां च मध्ये सञ्जाते गोलिकाप्रहारे आतङ्कवादिद्वयं व्यापादितं। मुल्हुरा जैनापूर् जनपदयोर्मध्ये आतङ्कवादिनां सञ्चारः अभिज्ञात्वा भारतसीमासुरक्षासैनिकाः तत्र उपागताः। ततः अन्वेषणावसरे आतङ्कवादिनः गोलिकाप्रहारान् प्रयुक्तवन्तः। अस्यां घटनायां सुरक्षाबलभटैः तेभ्यः आतङ्कवादिभ्यः आयुधानि स्वाधीनानि कृतानि। भारते करोना संक्रमणमितिः परिगणनीयतया अपचिता भवति। तथैव देशे करोना स्वस्थतामितिः दिनानुदिनम् अभिवर्धते इति केन्द्रीय स्वास्थ्यकल्याणमन्त्रित्वकार्यालयेन संसूचितम्। असम मिजोराम राज्य जनतायाः मध्ये ह्यस्तने सञ्जाते विवादे परिष्कारमार्गः संसूच्यते इति केन्द्रीय गृहमन्त्री श्री अमित शाह वर्यः आश्वासयत्। असम मिजोरम राज्य सीमा विवादः परस्परसङ्घर्षणायाः हेतुरभवत्। अनेन तद्राज्यपौरेषु केचन व्रणीभूताः जाताः। अस्मिन् सन्दर्भे असमराज्य मुख्यमन्त्री श्री सर्वानन्द सोनुवालवर्यः मिजोरम मुख्यमन्त्री श्री जोरान्थङ्गावर्यः तक्षण स्वीकरणीय सुरक्षाचर्याः प्रति अमित शाह वर्येण दृश्यश्रवणमाध्यमेन अभिभाषितवन्तौ। भारते करोना संक्रमणं विरुध्य अनुसरणीयमार्गाः अभिनन्दनीयाः। अस्य महाव्याधेः संक्रमण निवारणाय सूच्यौषधपरीक्षाः अतिशीघ्रगत्या प्रचलन्ति। अस्मिन् विषये भारतदेशः वैश्विकदेशानाम् आदर्शप्रायः भवति इति च माइक्रोसाफ्ट संस्थायाः कार्यदर्शिना बिल् गेट्स् वर्येण भारतस्वास्थ्यसुरक्षाविभागः प्रशंसितः। केन्द्रीय साङ्केतिकविद्यामण्डल्या इत्युक्ते AICTE संस्थया प्रकटितं यत् प्रथमवर्षीय अभियान्त्रिककक्ष्याः आगामि डिसेम्बर् 1 दिनाङ्कात् आरप्स्यन्ते इति। अपि च विद्यावर्षस्य पाठ्यप्रणालिका अपि तया मण्डल्या एव विकसिता। प्रवेशानाम् अवधिः नवम्बर् 30 दिनाङ्कपर्यन्तम् इति तत्र विहितम्। भारतवायुसेनायाः पक्षतः भारतरक्षणाभिवृद्धिमन्त्रालयेन इत्युक्ते DRDO संस्थया अद्य ओरिस्सातीरप्रान्तात् इतोप्येका क्षिपणिः प्रयुक्ता। एषा क्षिपणिः लक्ष्यं प्राप्ता। अनेन भारतवायुसेना इतोपि बलोपता अभवत् इति वायुसेनाविभागः अभिप्रैति। त्रिलिङ्गाणस्य राजधान्यां तीव्रजलौघदुष्प्रभावे सञ्जाते एतावता तमिळनाडुराज्यस्य सर्वकारः 10 कोटिरूप्यकाणि साहाय्यनिधिरूपेण अददात्। ह्यः भारतराजधानी देहली मुख्यमन्त्री श्री केज्रीवाल् वर्येणापि 15 कोटिरूप्यकाणि प्रदत्तानि। त्रिलिङ्गाणा मुख्यमन्त्री श्री चन्द्रशेखररावः साहाय्यकचर्या परिकल्पितुम् आन्ध्रप्रदेशमुख्यमन्त्रिणं श्री जगन्मोहनरेड्डिनं साहाय्यम् अयाचत। द्रव्यसाहाय्यं कृतवते तमिळनाडुराज्यमुख्यमन्त्रिणे तथैव 15,000 कोटिरूप्यकाणि प्रदात्रे देहली मुख्यमन्त्रिणे च श्री चन्द्रशेखररावः धन्यवादान् समार्पयत्। अपि च ह्यः पुनरेकवारं भाग्यनगरे तीव्रजलप्लवस्य उद्धृतिः सञ्जाता। क्वचित् गृहाणि निमज्जनानि। मार्गेषु वाहनसम्मर्दः अत्यधिकः आसीत् इति अस्माकं वार्ताहरेभ्यः समाचारः श्रूयते इति वार्ताः। अद्यतनसुभाषितम्। जन्मान्तरकृतं पापं
व्याधिरूपेण बाधते तच्छान्तिरौषधैः दानैः जपहोमसुरार्चनैः। अर्थात् गतजन्मसु समाचरितानि पापानि एव अस्मिन् जन्मनि व्याधिरूपेण प्राणिनः बाधन्ते। तादृशानां पापानां निवृत्तिः औषधसेवनेन, दानकरणेन, जपहोमानां समाचरणेन, देवपूजनेन च भवतीति। अस्तु, श्वः नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना।